इदानीम् अस्माकं लघुशब्देन्दु शेखरस्य कारकप्रकरणस्य प्रथमसूत्रं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा एतस्य अवतरणम् अस्माकम् आचार्येण श्रीमता नागोजीभट्टमहोदयेन सौजसमोट् इति विहितस्वादीनाम् अर्थविशेषव्यवस्थां दर्शयितुम् आह प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा। अत्र चिन्तनीयम् अस्माभिः गतशुक्रवासरे मया उक्तमासीत् अस्य प्रकरणस्य नाम विभक्त्यर्थप्रकरणम्। विभक्त्यर्थप्रकरणे तत्र तिस्रा विभक्तयः भवन्ति, सुविभक्तिः, तिङ्विभक्तिः, प्राग्दिशो विभक्ति। एतासां तिस्रीणां विभक्तीनाम् अत्र निरूपणं न वर्तते। कथम् उच्यते विभक्त्यर्थप्रकरणम्? किञ्च अस्मिन् सूत्रे किम् अस्य प्रकरणस्य अपरं नाम किं वर्तते? कारकप्रकरणम्। न हि केवलम् अस्मिन् प्रकरणे कारकाणामेव निरूपणं वर्तते, अपि तु कारकव्यतिरिक्तानाम् अपि सम्बन्धादीनामपि निरूपणं वर्तते। तथा च कथम् अस्य नाम कारकप्रकरणम्, कथम् अस्य नाम विभक्त्यर्थप्रकरणम्? तदानीं यद्यपि अस्माकं तिस्रा विभक्तयः भवन्ति, सुबर्थविभक्तीनामेव अत्र निरूपणं वर्तते। यद्यपि विभक्तिशब्दः समुदाये प्रसिद्धः तथापि अवयवस्य वाचको भवति। यथा वयं चिन्तयामः प्रकरणवशात्, यथा अस्माकं गमोहस्वादिगमननित्यमिदं सूत्रं किं करोति? गमुटागम। गमुट इति अस्माकं प्रत्याहारः। प्रत्याहारे किं भवति? न हि गमुट इति आगमः, अपि तु गुट नुट नुट एते अस्माकम् आगमाः यथा अवयवेषु ऊटसम्बन्धः भवति। तद्वद् यद्यपि एताः तिस्रा विभक्तयः भवन्ति, तद अवयवभूताः तात्पर्यविभक्तिवाच्याः अस्माकं सुप्रत्ययाः, तिङ्प्रत्ययाः, प्रागदेशीयाः प्रत्ययाः तदेकदेशभूताः अस्माकम् आगताः। इदानीं सुप्रत्ययः एतावता तदेकदेशमादाय अस्य विभक्त्यर्थप्रकरणम् इति नामोल्लेखः कृतः। उत वा यतोहि अत्र तिङ्समानाधिकरणे प्रथमा इत्यादि वार्तिकबलेनापि अत्र किं भवति? यदस्माकं तिङ्सुये अर्थाः कर्तृकर्मदयः तेषामपि अत्र तिङ्समानाधिकथनद्वारा परम्परया यद् किञ्चित् निरूपणं वर्तते। एवञ्च पञ्चम्यास्तसिल, यतोहि पञ्चमीनाम् यदि निरूपणं भवति ततः तसिल प्रत्यादीनां निरूपणं भविष्यत्येव इति कृत्वा अपि अस्य नाम विभक्त्यर्थप्रकरणं कृतम्। अपरं नाम अस्य वर्तते कारकप्रकरणम्। कारकप्रकरणम् अस्य नाम वर्तते। यद्यपि अस्मिन् प्रकरणे कारकाणां निरूपणं बाहुल्येन वर्तते इति कृत्वा किं वक्तव्यं? तत्र बाहुल्याभिप्रायेण उपदेशाः भवन्ति मल्लग्रामवत् इति सिद्धान्तेन तदवादस्तदवाद वैशस्यात् तदवादस्तदवाद इति अस्माकं ब्रह्मसूत्रदृशा अस्य कारकाणां बाहुल्यं वर्तते इति कृत्वा अस्य कारकप्रकरणं नाम वर्तते। परन्तु अस्मिन् कारकप्रकरणे कारकाणां बाहुल्यात् कारकप्रकरणम् आरम्भे एव अस्माकं यत् सूत्रं लिखितं श्रीमता भट्टोजीदीक्षितेन प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा इदं सूत्रं कारकेत्यधिकारे न वर्तते। तर्हि कथम् अस्य कारकप्रकरणे उल्लेखः? किञ्च श्रीमता भट्टोजीदीक्षितेन
शेषे षष्ठीसूत्रवृत्तौ लिखितं वर्तते प्रादिकारक प्रादिपदिकार्थव्यतिरिक्तः शेषः। एतावता प्रादिपदिकार्थस्य कारकत्वेन उल्लेखः न भट्टोजिदीक्षितेन कृता। किं भट्टोजिदीक्षितः अस्य सूत्रस्य कारकविभक्तित्वेन ग्रहणं करोति न वा इति भवति विदुषां मनसि सन्देहः। तादृशसन्देहनिवृत्तये अस्माकम् आचार्यः श्रीमान् किं नागोजिभट्टः किमपि यत्र वदति इदमपि सूत्रं कारकप्रकरणे यद् वर्तते प्रातिपदिकात् लिङ्गपरिमाणवचनसूत्रम् इदमपि क्रियायोगे प्रवर्तते। ततः प्राक् तेन कथितं सौजसमोट इत्यादि विहितस्वादीनाम् अर्थविशेषव्यवस्थां दर्शयितुम् आह। अत्र यद्यपि अस्माकं स्वादि विभक्तीनाम् एकत्वं द्वित्वं बहुत्वम् इति अर्थाः पूर्वं सामान्यतया कथिता। एवञ्च इदानीम् अर्थविशेष कस्याः विभक्तेः कः विशेषः? यतो हि एकत्वं द्वित्वं बहुत्वं तु सर्वासां विभक्तीनां तत्र एकवचनसंज्ञकानां तत्र प्रथमायापि एकत्वं द्वितीयायापि एकत्वम् आगच्छति इति रीत्या द्वित्वबोधिका अपि आगच्छति बहुत्वबोधिकापि तत्र तत्र आगच्छति। एतावताः सप्तविभक्तयाः सप्तविभक्ति कृत्वा द्वित्वबोधिकाः बहुत्वबोधिकाः एकत्वबोधिका इति कृत्वा अस्माकं सन्देहः किमस्ति? यतो हि अस्माकम् एकत्वविवक्षायां सु भवेत् अं भवेत् ता भवेत् गे भवेत् गस् भवेत् गस् भवेत् अथवा गी भवेत्। द्वितीयविवक्षायाम् औट् औ औ औट् इत्यादि रूपेण भ्यां भ्यां भ्याम् ओस् ओस् इति सर्वेपि भवेयुः खलेकपोतन्यायेन वह एकः कश्चन भवेत्। तथैव बहुत्वविवक्षायां जस सस भिस भस भस आम सुख इति सप्तविभक्तयाः एताः सप्तविभक्तयाः प्राप्ताः। किं तावत् कर्तव्यं? तादृश अव्यवस्था जाता पुनः इदानीं विशेषव्यवस्थां सम्पादयितुं निरूपयति अस्माकं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमम्। अत्रापि लिखितं विहितस्वादीनां तत्र नियमविधानम् अविहितानां नियमः इति कल्पः कदाचित् वयं वक्ष्यामः। इदानीं विहितस्वादीनाम् अर्थविशेषव्यवस्थां प्रथमायाः एकत्वातिरिक्तः या विशेषः अर्थः द्वितीयायाः एकत्वातिरिक्तः या विशेषो अर्थः तचार्थः द्योतकत्वेन भवेन्नाम वाचकत्वेन भवेन्नाम इति अन्या कथा। तथापि अत्र अर्थविशेषव्यवस्थां दर्शयितुम् आह प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा। तथा च इदं सूत्रं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा इदं सूत्रं द्विपदात्मकं वर्तते। प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे इति सप्तम्यन्तं पदं, प्रथमा इति प्रथमान्तं पदं। प्रथमा इति अस्माकं प्रत्ययबोधकपदं, प्रातिपदिकात् लिङ्गपरिमाणवचन इति निमित्तबोधकपदं। तथा च अत्र अस्माकं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे इति एतत् पदं समस्तम्। अत्र अस्माकं वर्तते द्वन्द्वगर्भ तत्र तत्पुरुषः समासः। तथा च प्रातिपदिकार्थस्य लिङ्गञ्च परिमाणस्य वचनञ्च इति प्रातिपदिकात् लिङ्गपरिमाणवचनानि तान्येव प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रं तस्मिन् प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे इति रीत्या तत्र द्वन्द्वगर्भ तत्पुरुषसमासः भवति। अत्र प्रातिपदिकार्थः एकः वर्तते लिङ्गमिति अपरं समस्तघटकपदं तथा च परिमाणः एवञ्च वचनम् इत्यादि रूपेण अत्र यद् निरूपितं वर्तते तत्र प्रातिपदिकार्थ इदमपि अस्माकं समस्तं प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः। तत्रापि प्रातिपदिकमपि अस्माकं समस्तम् एवञ्च तद्धितान्तं पदं पदम् इति प्रतिपदं पुनः प्रतिपदम् अर्हति इति प्रातिपदिकम् इति कृत्वा प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः।
एवंच अत्र अर्थशब्द अर्थयाच्यायमिति धातुद्वारा झञ् प्रत्यय कृते सति अर्थशब्दः निष्पद्यते तस्य भवति धातूनाम् अनेकार्थत्वसिद्धान्तात् अर्थ्यते बोध्यते असौ अर्थः अर्थो नाम बोधविषयः एवंच प्रादिपदिक इत्यर्थः जन्यत्वं प्रादिपदिकजन्य बोधविषयीभूतो अर्थः प्रादिपदिकार्थः ये प्रादिपदिक पदेन अत्र प्रादिपदिक संज्ञकः शब्दः अत्र ग्राह्यः तथा च प्रादिपदिक पदवत् जन्य बोधविषयीभूतो अर्थः प्रादिपदिकार्थः इति फलति अत्र प्रातिपदिक पदवता यद् वर्तते अस्माकं रामादिकं तज्जन्यः न अर्थः तद्जन्य अस्माकं शक्तिज्ञः सहकारेण उपस्थितिः तत्र जन्या भवति एतावता प्रातिपदिकजन्या या उपस्थितिः तायद् उपस्थितिविषयीभूताः ये अस्माकम् अर्थाः भवन्ति ते सर्वेपि प्रातिपदिकार्थ पदेन उच्यन्ते तदानीम् अस्माकं प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः प्रातिपदिकं किं किं भवति तदानीं सामान्यतया अस्माकं प्रातिपदिकसंज्ञा विधायकं सूत्रद्वयं कृत्तद्धितसमासाश्च अर्थवधातुरप्रत्ययः प्रातिपदिकम् उभाभ्यां सूत्राभ्यां विधीयमानाय अस्माकं प्रातिपदिकसंज्ञा तस्य यद् उद्देश्यभूतं वर्तते तदेव अस्माकं प्रातिपदिक अर्थः वर्तते इति कृत्वा अस्माकं प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः प्रातिपदिक पदवतः पदेन यह वर्तते उपस्थितो अर्थः स एव प्रातिपदिकार्थः यथा अस्माकं यतो हि प्रातिपदिकपदेन सामान्यतया प्रसिद्धोऽयं श्लोकः स्वार्थं च स्वार्थो द्रव्यं च लिङ्गं च संख्याकारकमेव च अमी पञ्चैव नामार्थः त्रया केषाञ्चिदग्रिमाः इति सिद्धान्तेन पञ्चकं प्रातिपदिकार्थः उत वा त्रयः अस्माकं प्रातिपदिकार्थाः भवन्ति इति द्वौ पक्षौ भवतः भगवता श्रीमता पाणिनिना अस्माकं किमपि प्रयत्नं वर्तते तदानीम् एतत् लिङ्गग्रहणसामर्थ्यात् अत्र भिन्नतया प्रातिपदिकार्थग्राह्यः अन्यत्र तु अस्माकं स्वार्थः स्वार्थपदेन अस्माकं किं वर्तते धर्मः विवक्षितः तथा च स्वार्थः वर्तते प्रातिपदिकस्य अर्थः इत्यत्र जात्याख्यामेकवचन बहुवचनन्यतरस्याम् इति अस्माकं सूत्रमेव मानं तथा च स्वरूपाणाम् एकशेष एकविभक्तौ इदं सूत्रमस्माकं मानं द्रव्यपदार्थे एवञ्च स्वार्थद्रव्य लिङ्गमपि अस्ति अस्माकं प्रातिपदिकस्य अर्थः समोर्नपुंसकात् तस्मात् छतो नपुंसि ह्रस्वो नपुंसके प्रातिपदिकस्य स्त्रियाम् इत्यादि भाष्यात् अस्माकम् आगच्छति लिङ्गमपि अस्माकं प्रातिपदिकार्थः एवञ्च स्वार्थद्रव्यलिङ्गसङ्ख्याः वर्तते त्वामावेकवचने इत्यादि शास्त्रप्रामाण्यात् अस्माकम् एकत्वविशिष्टविस्मद एकत्वविशिष्ट अस्मद् इति अर्थः भवति तदानीम् अस्माकं तत्र त्वामावेकवचन इत्यत्र एकवचनम् एकत्वं भूते न एकवचनसंज्ञकः एतस्मात् किमागतम् अस्माकं प्रातिपदिकस्य अर्थः संख्यापि वर्तते तथा स्वार्थद्रव्यलिंग संख्या अपरः वर्तते अस्माकं पंचमः प्रातिपदिकार्थः कारक तदानीं किं भवति इदुदूतौ सप्तम्यर्थे इदं सूत्रं सप्तम्यर्थे विद्यमानम् ईदन्तम् ऊदन्तम् इति ब्रवीति तेन सूत्रेण आगच्छति अस्माकं कारकमपि प्रातिपदिकार्थः तथा सति अस्माकम् इति पंचमपि इति सर्वेपि पंच अपि प्रातिपदिकार्थाः भवन्ति इति अग्रे एव अनेनैव ग्रन्थकारेण चर्चा चर्चनीया वर्तते
आ रहा है बात तो आगे चल रहा है, आ रहा है, चले आ रहा है, चलते रहो ठीक है? आया थी समायांति शब्दः समायांति नायन्ति कथं भवति ध्वनि कथं नायाति ध्वनि कथं आयाति विलम्ब में चला हाँ इदानीम् अस्माकम् इति रीत्या पंचकं प्रातिपदिकार्थः अयं सिद्धान्तः आगच्छति तदहं वक्ष्यामि पश्चात् इदानीं नागेशः यां प्रतिज्ञां कृतवान् इदमपि सूत्रं क्रियायोगे एव प्रवर्तते इत्यस्मिन् विषये अहं वदामि तत्र किमस्ति इदमपि सूत्रमिति कथयति अत्र इदं नाम प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा इदं सूत्रमपि अस्माकं क्रियायोगे प्रवर्तते इति कृत्वा इदं सूत्रं कारकपदवाच्यं भविष्यति अर्थात् अनेन सूत्रेण या प्रथमा नियम्यते तस्याः अपि कारकत्वम् अर्थः आगच्छति तदा अपिनः इतरेषां समेषां तत्र संग्रहः कृतो वर्तते इदानीम् अस्माकं किमस्ति इदमपि सूत्रं क्रियायोगे एव प्रवर्तते कुतः प्रवर्तते तदा वदति अन्ततो अस्तिक्रियायाः सर्वत्र सत्त्वात् अस्तिर्भवन्ति परा अप्रयुज्यमानोऽपि अस्ति इति भाष्यप्रामाण्यात् अस्माकं यत्र कापि क्रिया न दृश्यते तत्र अशुभि आक्षिप्यते इति लौकिकन्यायेनापि तत्र क्रियावाचकं पदम् अध्याहृत्य यत्र क्रियावाचकं पदं न श्रूयते तत्र वाक्यस्य रचना करणीया अत्र किमस्ति अस्माकं क्रियायोगे प्रवर्तते इदं सूत्रम् अत्र भाष्यं मानं सन्देहः कुतः आगतः कारकप्रकरणे वर्तते एव यतो हि भट्टोजीदीक्षितेन कारकप्रातिपदिकार्थव्यतिरिक्ता शेषा इति षष्ठीशेषे सूत्रे विवरणं कृतं तेन अत्र सन्देहः आगतः किमस्ति अस्माकम् इदं सूत्रं कारक प्रकरणे यद् वर्तते प्रातिपदिकात् लिङ्गपरिमाणवचन तर्हि इदं यद् वर्तते कारकात् व्यतिरिक्तं वा कारकान्तः इति सन्देहम् आदाय अस्माकम् आचार्यः कथयति इदमपि सूत्रं यथा कारक अधिकारे पठिताः यस्माकं विधयः तेषां तत्र कारकत्वव्यवहारो भवति तथा इदमपि इदमस्माकं सूत्रं क्रियायोगे प्रवर्तते अन्ततो अष्टक्रियायाः सर्वत्र सत्त्वात् अत्र सामान्यतया वयं ब्रूमः तदा प्रमाणत्वेन तब्रवीति अग्रे कारकविभक्तित्वेन भाष्ये व्यवहारः कथं तदानीम् उच्यते अस्माकं प्रथमायाः क्रियायां साक्षात् अन्वयो न वर्तते तदानीं कश्चन भवति क्रियाजनकत्वं कारकत्वं जनकत्वं च साक्षात् सम्बन्धेन तत् एवं न वक्तुं शक्यं यतो हि अस्माकं
यद् वर्तते अधिकरणकारकं तद् परम्परया तत्र क्रियायाम् अन्वेति तथैव इदमपि अस्माकं प्रातिपदिकार्थ लिङ्गपरिमाणवचनमात्रे प्रथमा एतद्द्वारा यद् वर्तते प्रथमा तद् प्रथमान्तपदस्य कर्तृद्वारा क्रियायाम् अन्वयो भवति। एतावता क्रियायाम् अन्वितत्वात् प्रथमान्तपदार्थस्य तस्मात् कारकत्वं समायाति। अत्र कथयति कथमन्वयो वर्तते आख्यातार्थकर्त्रादीना अभेदान्वयेन तद्वारकः क्रियायोगो बोध्यः। तात्पर्यं साक्षात् प्रथमान्तार्थस्य क्रियायाम् अन्वयो नास्ति। यथा अस्माकं देवदत्तः अस्ति इत्यत्र समन्वयः अस्माभिः क्रियते। देवदत्ता अस्ति इत्यत्र तिप या प्रत्ययः वर्तते सा कर्तरि आगता। तत्र कर्तरि कदा आगच्छति तदानीं सामान्यतया लः कर्मणिचाभावे च कर्मकेभ्यः इति शास्त्रबलात् शेषे प्रथमा इति कृत्वा प्रथम पुरुषः भवति। तत्र युष्मद्रूपे समानाधिकरणे स्थानिन्यपि मध्यमा इति सर्वं सूत्रम् अन्ते तत्र यदा युष्मद्विषयता न भवति असमद्विषयता न भवति तदानीम् अस्माकं प्रथम पुरुषः भवति। तत्र युष्मद्पदे समानाधिकरणे स्थानिन्यपि मध्यमा इति समानाधिकरणे एतस्य अर्थः श्रीमता भट्टोजीदीक्षितेन लिखिता तिङ्वाच्यकारकवाचन युष्मदि प्रयुज्यमाने अप्रयुज्यमाने वा मध्यमः स्यात्। एवम् अस्ति। तदानीं किं वक्तव्यं भवति अस्माकं सा कथयति तिङ्वाच्यकारकवाचनी। अत्र अयं यः अर्थः लिखितः तस्मिन् सूत्रे सः अर्थः समानाधिकरणे एतस्य पदस्य। तथा च तिङ्समानाधिकरणे प्रथमा इति भाष्यकारः अपि वदति तिङ्समानाधिकरणे। अत्र समानाधिकरणपदार्थः तिङ्वाच्यवाचकत्वं। यथा भट्टोजीदीक्षितेन लिखितं तिङ्वाच्यकारकवाचनी तेन आगच्छति तिङ्वाच्यवाचकत्वं समानाधिकरण्यं। तथा च एकत्र तिङ्वाच्यवाचकत्वम् इति समानाधिकरण शब्दार्थः लिखिता एकत्र भिन्नतया लिखिता स समानार्थ एव। तत् प्रतिपाद्य प्रतिपादकत्वं समानाधिकरणत्वम्। अर्थात् तिङ्ः यत् प्रतिपाद्यं तस्य प्रतिपादकं यदा अस्माकं युष्मद् भवति अस्मद् भवति तदानीं किं भवति मध्यम पुरुषः भवति एवञ्च उत्तम पुरुषः भवति। तदभावे अस्माकं प्रथम पुरुषः भवति। इदानीं यथा अस्माकं देवदत्ता अस्ति इत्यत्र अस धातुत्तरजः तिप् प्रत्ययः तेन प्रत्ययेन कर्तः वाच्या तिङ्वाच्यः तस्यैव कर्तुः वाचकः देवदत्तः अपि वर्तते इति कृत्वा तिङ्वाच्य वाचकत्वम् आगच्छति अस्माकं देवदत्ते। तस्मात् विभक्ति आगच्छति तस्मिन् अर्थे अस्माकं विभक्ति आगता। तदानीं प्रथमा भवति तिङ्वाच्यवाचकात्। एवञ्च तिङ्ः प्रतिपाद्यः का वर्तते कर्ता कर्म तत् प्रतिपादकम् अस्माकं देवदत्तादिकम्। एतावता तिङ् प्रतिपाद्य प्रतिपादकत्व रूप समानाधिकरणम् आगच्छति तस्मात्। परन्तु अत्र एतत् चिन्तनीयं तिङ् प्रत्ययेन यः कर्ता उक्तः सा कर्ता अस्माकं कर्तृत्वेन वदति। एवञ्च यदा प्रथमा गच्छति यस्मात् प्रातिपदिकात् देवदत्तादि प्रातिपदिकात् तच्च देवदत्तादिकं प्रातिशिकरूपेण वदति। अतएव कश्चन अत्र भेदः वर्तते। यस्माकं तिङ्पदेन वाच्यायाः कर्ता सः कर्तृत्वेन कर्तारं ब्रूते। पुनः यस्मात् प्रथमा गच्छति सः प्रातिशिकरूपेण किं पृथक् पृथक्तया ब्रूते। प्रातिशिकरूपेण पृथक् पृथक्तया ब्रूते। अत्र किमस्ति अस्माकं देवदत्तः इति प्रातिशिकरूपेण प्रथमया प्रतिभाति। अत्र तिङ्ः कर्तृत्वेन कर्तारं ब्रूते। तथा च तिङ्वाच्य वाचकत्वं
तिङवाच्येद वर्तते तदवाचकं तदपि एवञ्च तिङः यद् प्रतिपाद्यं तत् प्रतिपादकं यद् भवति ततः किं भवति अस्माकं मध्यम उत्तम तदवाचकात् तदा इस्मद् अस्मद् भवति ततः प्रथमा आगच्छति। तस्मात् अस्माकं तिङः कर्तृत्वेन कर्तारं ब्रूते एवञ्च यत् तिङवाच्यवाचकं यद् वर्तते तत् प्रातिष्ठिकरूपेण बोधयति। अतः अस्ति अत्र तत्र किंचित भेदः एवञ्च अभेदोऽपि वर्तते। यथा घटः पृथिवी इत्यत्र किमस्ति, यद्यपि पृथिवी पदवाच्यः घटोऽपि वर्तते तथैव अत्र तिङः सामान्यतया कर्तृत्वावच्छिन्नं कर्तारमुपस्थापयति। यथा पृथिवी पृथिवीत्वावच्छिन्नं पृथिवीम् उपस्थापयति, घटः घटत्वेन घटत्वावच्छिन्न यवर्तते तादृशम् अर्थम् उपस्थापयति इति कृत्वा यथा तत्र सामान्य विशेषः वर्तते तदव अत्रापि सामान्य विशेषरीत्या समानाधिकरणत्वम् एकार्थबोधकत्वम् आगच्छति। तथा च यथा पृथिवी घट इत्यत्र घटः प्रातिष्ठिकरूपेण ब्रूते एवञ्च पृथिवी पृथिवीत्वेन घटं ब्रूते अर्थात् प्रातिष्ठिकरूपेण नाम पृथक् पृथक्तया वदति। तथैव अत्रापि अस्माकं यः प्रथमायस्मादागच्छति तच्च वर्तते अस्माकं प्रातिपदिकं प्रातिष्ठिकरूपेण कर्तारं बोधयति। तिङस्तु किं करोति कर्तृत्वेन कर्तारं बोधयति इति कृत्वा तिङवाच्य कारकवाचक वर्तते। तस्मात् किमागच्छति प्रथमादिकं भवति। अतः तिङसमानाधिकरणे प्रथमा इति वार्तिकवचनात् तिङवाच्य कारकवाचने एतादृश विवरणात् किमागच्छति अस्माकं प्रथमा याः अपि कारकत्वम् अर्थः भगवता पाणिनिना अपि अभिप्रेतो वर्तते युष्मद्विपदे समानाधिकरण स्थानिन्यपि मध्यमा इति शास्त्र प्रामाण्यात्। तिङसमानाधिकरणे प्रथमा इति भाष्य प्रामाण्यात् अस्माकं किं वर्तते, इयं या प्रथमा सा कारकत्वं ब्रूते। तथा च अपरं वर्तते अस्माकं भाष्यमानं संयुक्ते प्रधाने पुत्रेण सागता पिता इदानीं कथयति अप्रधाने इति किं, तदानीं पितृ शब्दादपि किं प्राप्नोति तृतीया, तदानीं भाष्यकारेण उक्तं खलु उपपदविभक्तेः कारकभक्तिर्बलीयसी इति साक्षात् प्रथमायाः कारकत्व विभक्तिं ब्रुवता भगवता भाष्यकारेण प्रथमायाः कारकत्वम् अंगीकृतम्। अतः श्रीमता महर्षिणा पाणिनिनापि अस्य कारकत्वम् प्रथमायाः कारकत्वम् अंगीकृतम्। तथा च अस्माकं वार्तिककारेण तिङसमानाधिकरणे प्रथमा इति कृत्वा तस्य प्रथमायाः कारकत्वम् उच्यते। एवञ्च भाष्य प्रामाण्यात् साक्षात् कंठरवेणैव भाष्यकारः वदति उपविभक्ते कारकभक्तिर्बलीयसी अस्याः कारकविभक्तित्वम्। एवञ्च इदानीम् अस्माकं या अस्माकं प्रथमान्तपदं तदुपस्थाप्यो या अर्थः सा अर्थः अस्माकं पुनः तिङर्थे अन्वेति, तिङर्थद्वारा कर्तरि अन्वेति, क्रियायाम् अन्वेति इति कृत्वा प्रथमायाः परम्परया क्रियायाम् अन्वयात् एतावतः अस्माकम् इयं या वर्तते प्रथमा विभक्तिः सः कारक विभक्ति भवति। तथैव अत्र लिखति इदमपि क्रियायोगे प्रवर्त अन्ततो अस्ति क्रियायाः सर्वत्र सत्त्वात्। सर्वत्र इत्यस्य तात्पर्यं न हि रामागच्छति इत्यत्र अस्ति क्रियाः भवति, देवदत्तः पचति। सर्वत्र इत्यस्य तात्पर्यं यत्र अस्माकं क्रियावाचकपदं न वर्तते तत्र यथा वृक्षः घटः इत्यादि स्थलेषु एतद् अभिप्रायेण कथयति क्रिया अप्रयुक्त साकांक्षी स्थले किं भवति अस्माकं सर्वत्र तस्य तात्पर्यं न हि प्रयोगावच्छेदकावच्छेदेन अत्र अस्ति क्रियायाः विवक्षा वर्तते। अन्यथा घटः किं भवति, घटः वर्तते इत्यतु साधु, परन्तु देवदत्तः पचति इत्यत्रापि अस्ति क्रियायाः अन्वयापत्तिः।
तस्मात् सर्वत्र एतस्य तात्पर्यं वर्तते यत्र क्रियावाचक पदं न श्रूयते तादृश प्रयोगावच्छेदकावच्छेदेन अस्ति क्रियायाः अध्याहारः कर्तव्यः तेन अस्ति क्रियायाः सर्वत्र सत्वात् प्रयुज्यमानत्वेन अथवा अप्रयुज्यमानत्वेन सत्वात्। इदानीम् आख्यातार्थकर्तादीनाम् अभेदान्वयेन प्रथमान्तपदार्थस्य अस्माकम् आख्यातार्थकर्तरि वा आख्यातार्थकर्मणि वा देवदत्तेन ग्रामः गम्यते देवदत्तः ओदनं पचति इति कर्तृद्वारा एवं च देवदत्तेन ग्रामः गम्यते इत्यत्र तिङर्थयः वर्तते कर्मद्वारा ग्रामस्य तत्र क्रियायाम् अन्वयो भवति गमनक्रियायाम् इति कृत्वा अत्र क्रियावाचकत्वात् एतावत् तदेव कथयति तद्वारकः कर्तृकर्मद्वारकः क्रियायोगः सम्बन्धः बोधव्यः प्रथमान्तपदार्थस्य तथा च प्रथमान्तार्थस्यापि क्रियाजनकत्वात् एतावता यथा अस्माकं क्रियाजनकं द्वितीयान्तं भवति तृतीयान्तं भवति तथैव अस्माकं प्रथमान्तार्थस्यापि क्रियाजनकत्वात् अस्याः कारकविभक्तित्वेन भाष्ये व्यवहारः चिन्तनीयः। किं लिखति कारकविभक्तित्वेन भाष्ये व्यवहारः कृतः कुतः क्रियाजनकत्वात् कारकविभक्तित्वेन व्यवहारः कृतः कारक अधिकार पठितत्वेन व्यवहारः न कृतः। किं तावत् व्यवहारं प्रति किं कारणं किं कारक अधिकारत्वेनैव व्यवहारः सम्पादनीयः वा क्रियाजनकत्वेन व्यवहारः सम्पादनीयः। क्रियाजनकत्व व्यवहारेण अस्याः कारकविभक्तित्वम् आगच्छति तथा कारके अधिकारे नास्ति कारक अधिकार पठितत्व रूपमत्र कारकत्वं नास्ति। यथा इदानीमेव भाष्य तत्र सूत्रम् युष्मद्युपदे समानाधिकरणे स्थानिन्यपि मध्यमा अत्र एकाधिकरणस्य विवरणं कृतं तद्वारा वयं चिन्तयामः पाणिनेरपि अस्य सूत्रस्य कारकत्वेन व्यवहारः कल्पनीयः अनेन सूत्रेण विहिताया विभक्ति तस्याः कारकत्वेन व्यवहारः कल्पनीयः। एतावता यदा कारकत्वेन व्यवहारः पाणिनेरपि अभिप्रेतः तर्हि कथं न कारके इत्यधिकारेव पाठः कृतः तत्रे पठनीयमासीत् यत्र सन्देह एव न भवेत् सन्देहशून्यत्वेन तदानीं निर्भ्रान्तिः स्यात् कथं तत्र कारके इत्यत्र पाठः न कृतः। किञ्च यदि कारकपाठः न क्रियते तदानीं किं विनिगमकं तदानीम् एवं वयं वक्तुं शक्नुमः किमस्ति युष्मद्युपदे समानाधिकरणे स्थानिन्यपि मध्यमा एतदादि सूत्रप्रामाण्येनैव अस्माकं किं भवति तिङवाचकारकवाचन इत्यादि विवरणवशादेव प्रथमायाः कारकत्वं सिद्धम् अतः सिद्धत्वात् पुनः कारक अधिकारे तस्य व्यावृत्तिर्न भविष्यति इति कृत्वा संभवता भगवता पाणिनिना एवं व्यवहारः कृतः। व्यवहारद्वारा वयं कल्पयामः तत्र यतोहि प्रथमायाः कारकत्वम् अस्त्येव यतोहि प्रथमा व्यतिरिक्तानां यथा कर्मपचनी द्वितीया इत्यादि तत् उपविभक्तयः अपि सन्ति तद्वारा तत्र सन्देहः वर्तते अत्र सन्देहो नास्ति इति कृत्वा सः कारके इत्यधिकारे एतस्याः विभक्तेः पाठः न कृतः एवमपि केचन कल्पयन्ति। भवतूनाम् अस्य येन केन प्रकारेण कारक अधिकार पाठाभावेपि क्रियाजनकत्वात् अस्याः कारक विभक्तित्वेन व्यवहारः कल्पितः वर्तते। इदानीम् अपरः कल्पात्र अग्रे आगच्छति तथापि अत्र हम स्पष्ट प्रतिपत्तये कारक अत्र प्रातिपदिकात् लिंग परिमाण वचन मात्रे प्रथमा इदं यद् वर्तते सूत्रम् अनेन सूत्रेण या प्रथमा कृता सापि परंपरया प्रथमान्तार्थस्य क्रियायाम् अन्वयात् इयमपि अस्माकं कारक विभक्ति इति भाष्य प्रामाण्यात् वार्तिक प्रामाण्यात् सूत्र प्रामाण्यात् संपन्नम्।
अग्रे किमागच्छति इदानीं कारकप्रकरणे अस्य उल्लेखः वर्तते इति संगतं वर्तते इति आचार्येण श्रीमता भट्टोजीदीक्षितेन उक्तम्। इदानीं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा एतस्य कौमुद्यां किं वर्तते निरूपणप्रसङ्गे नियतोपस्थितिकः प्रातिपदिकार्थः इति उल्लेखः कृतः। तस्य सम्प्रति अवतरणं करोति। ततः प्राक् अहं किञ्चित् वदामि। यत्र किमस्ति प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा इदं सूत्रं द्वितीयाध्यायस्य तृतीयपादस्य इदं सूत्रं वर्तते। तत्र तृतीयपादात् पादस्य आरम्भे एव अनभिहिताधिकारः अनभिहिते इति सूत्रं वर्तते। तस्य अत्र सम्बन्धः अस्ति न वा, अर्थात् कुत्रापि अनुक्ते प्रातिपदिकार्थे अनुक्ते लिंगाधिक्ये प्रातिपदिकार्थे प्रथमा इत्यादिकं विवरणं मिलति न वा। सामान्यतया अस्माकम् अनिभिहिताधिकारे किमस्ति, केन अभिधानं तिङ् कृत्तद्धितसमासैः अभिधानं कृतं भवति। एतावता प्रातिपदिकेन अभिहितेति अनभिहितमेव वर्तते। अतः तिङ् कृत्तद्धितसमासैः अभिधानं नास्ति। तस्मात् किमागतम् अस्माकम् अनुक्तमेव वर्तते। पुनः अनुक्ते अनुक्त कथनं न संगतम्। यथा उष्णं बह्निं मानय इति कृत्वा बह्नौ तदा उष्णता तिष्ठत्येव, पुनः उष्णं बह्निं मानय इत्यत्र यद् उष्ण इति विशेषणं तदस्माकं व्यभिचाराभावात् निरर्थकतां लभते। तदवत्र प्रातिपदिकार्थस्य अनुक्तत्वात् अनुक्ते इति तत्र न लिखितं, कुतः व्यभिचाराभावात् संभवः अस्ति। यस्मिन् कल्पे अस्माकं तत्र परिगणनस्य प्रत्याख्यानं वर्तते, तदानीं किं स्यात्? यतोहि तदानीं किम् आगच्छति, प्रातिपदिकेन प्रातिपदिकार्थ उक्ते अनुक्तं नास्ति, अनुक्तत्वात् असंभवो वर्तते, असंभवात् अनिविहित इति पदं न युज्यते इति एकेन आचार्येण लिखितम्। अर्थात् यदा अस्माकं अभिधानं च प्रायः तिङ् कृत्तद्धितसमासैः इदं वर्तते, तदानीं तु अनुक्तमेव वर्तते। अनुक्तत्वादेव अस्माकं व्यभिचारो नास्ति। अतः अनभिहिते इति योजनां कृत्वा न लिखितं। धाराप्रवाहन्यायेन आगच्छेत् चेत् चिन्ता नास्ति। यदि अस्माकम् एतद् प्रत्याख्यानपक्षः यदा आगच्छति परिगणनस्य, तदानीं किं भवेत्? तदानीं स कथयति प्रातिपदिकेन उक्तत्वात् प्रातिपदिकार्थस्य उक्तार्थानाम प्रयोगः गच्छति अनभिहितेन। यतोहि प्रातिपदिकेन अभिहितत्वात् अनभिहितं नास्ति, असंभवात् तस्मिन् पक्षे अनभिहिते इति न संबध्यते। यथा एवं केनचित् उच्यते, तस्मात् अनभिहिते इति अत्र न लिखितमस्ति, केवलं सामान्येन लिखति प्रातिपदिकार्थमात्रे कौमुद्यां लिङ्गमात्राधिक्ये एवं च संख्यामात्रे च प्रथमा स्यात् इत्यादिकं विवरणं कृतम्। ततः प्राक् इदानीम् अस्माकं यद्वर्तते अनेन सूत्रेण प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा, एतत् सूत्रद्वारा या प्रथमा आगच्छति, सा प्रथमा केन रूपेण अर्थं बोधयति? सामान्यतया वयं चिन्तयामः, किमस्ति अस्माकं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा, एतत् किं करोति? तदानीम् अयमेव अर्थः। प्रथमा इति प्रत्ययबोधकं, प्रत्ययः प्रकृतिं वाञ्छति। तदानीं सर्वत्र प्रायः अयमेव अर्थः लिखितः वर्तते, प्रातिपदिकार्थ विशिष्टवाचकात् प्रातिपदिकात् प्रथमा एवं अर्थः कृतः। तदानीं लिखति एवं उच्यमाने गोपी इत्यादौ अपि प्रथमा भवति। यतो प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इयं परिभाषा तस्मिन् कल्पे प्रवर्तते।
यतो हि प्रादिपदिकार्थ विशिष्ट प्रादिपदिकम उद्देश्यत्वेन प्रथमायाम आगच्छति तदानीं प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणीति परिभाषा प्रवर्तते। यदि अयमर्थः स्यात् प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे अर्थात प्रातिपदिकार्थ वाची प्रथमा भवति, लिंगाधिक्य वाची प्रथमा भवति, परिमाण वाची प्रथमा भवति, तदानीं प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिर् न भवति। कुतो हि अत्र प्रातिपदिकत्वेन प्रातिपदिकम् उद्देश्य नास्ति। इदानीं किं कथयति? प्रातिपदिकार्थवाच्ये प्रथमा इति कथयति इति विवरणम्। तदानीं प्रातिपदिकग्रहणे लिंगविशिष्टस्यापि ग्रहणीयं परिभाषा न प्रवर्तेत तर्हि गोपी मृडानि इत्यादीनां कथं सिद्धि स्यात्? तदानीं सा ग्रन्थकारा वदति लिंगाधिक्येन। तदानीं वक्तव्यं लिंगमात्राधिक्यं सकथे अयमर्थः नास्ति, लिंग प्रत्यार्थाधिक्यं। लिंग प्रत्यार्थाधिक्यं तात्पर्यं यदा अस्माकं हिमानि भवति लिंग प्रत्ययः यदा युज्यति तद संयोगेन महत्वार्थः आगच्छति। एतावतः अयमपि लिंग प्रत्ययार्थ संयुक्तत्वा लिंग प्रत्ययार्थः वर्तते। तस्मात् प्रातिपदिक इदानीं लिंगाधिक्येन यदा अस्माकं प्रातिपदिकार्थवाच्ये प्रथमा इत्यस्मिन् कल्पे लिंगाधिक्येन अत्र प्रथमा भवति। अयम् एकः सिद्धान्तः। भवतु नाम प्रातिपदिकार्थ विशिष्टवाचकात् तस्मिन् पक्षे प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणम् इति अर्थः समायाति। यस्मिन् पक्षे अस्माकं भवति प्रातिपदिकार्थवाच्ये इति सप्तम्यन्तेनैव पाठः, तस्मिन् पक्षे लिंगाधिक्येन अत्र प्रथमा आगच्छति गोपी इत्यादिभ्यः। इदानीम् अस्माकं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा तदा कथयति अत्र भट्टोजीदीक्षितेन यद् लिखितं नीतोपस्थितिका प्रातिपदिकार्थः तस्य अवतरणम् अस्माकम् आचार्यः लिखति। किमस्ति अस्माकं ननु कृष्णादि शब्देषु लिंगस्यापि प्रातिपदिकार्थत्वात् लिंगग्रहणम् अनर्थकम् अत आह नियतोपस्थितिकः प्रातिपदिकार्थः। अत्र कृष्णादि शब्देषु लिंगस्यापि अर्थात वाचकता संबंधेन कृष्णादि शब्दे उपस्थितस्य लिंगस्यापि तथा अपिना इतरेषाम् अर्थानां वाचकता संबंधेन उपस्थितस्य। एवं च अस्याः पंक्तेः अर्थः कृष्णादि शब्देषु वाचकता संबंधेन वर्तमानस्य उपस्थितस्य लिंगस्यापि प्रातिपदिकार्थत्वात् प्रातिपदिकार्थानां प्रातिपदिकार्थ अंतर्भूतत्वात् लिंगग्रहणम् अनर्थकम्। कथं? यथा मया आदौ एव उक्तम् अस्माकं लिंगमपि प्रातिपदिकार्थः समूर्णपुंसकात् तस्मात् छसो नपुंसी स्त्रियाम् इत्यादि भाष्य प्रामाण्यात्। अथ च किं वर्तते? द्रव्येपि एवं कारकमपि एवं लिंगग्रहणं किमर्थम्? अर्थात् इदम् अस्य ग्रन्थस्य इदं तात्पर्यं सा वदति यदि अस्माकं लिंगवाचकता संबंधेन कृष्णादि शब्दे वर्तते एव तेनैव तस्य प्रातिपदिकार्थान्तरपातित्वात् प्रातिपदिकार्थग्रहणेनैव अत्र प्रथमा भविष्यति। पुनः पृथक्तया लिंगग्रहणं किमर्थं किं प्रयोजनम् इति आशंका वर्तते। तदाशंक्यता कथयति लिखति भट्टोजीदीक्षिता नियतोपस्थितिकः प्रातिपदिकार्थः यतो पंचकं प्रातिपदिकार्थः इति पक्षे वचनग्रहणमपि अनर्थकमस्ति। त्रयः इति प्रातिपदिकार्थः इति पक्षे लिंगग्रहणमेव अनर्थकम्। अतः नियतोपस्थितिका प्रातिपदिकार्थ एतद् वदति। यतो प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इत्यत्र प्रातिपदिकार्थ मात्र शब्दस्य प्रत्येकं योगः प्रातिपदिकार्थ मात्रे लिंग मात्राधिक्ये। नियमः द्वन्द्वादु द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते
इति कृत्वा अस्माकं किमस्ति यत्र प्रातिपदिकार्थमात्रे एतस्य अंशस्य तावदस्माभिः अर्थः उपस्थाप्यते। किमस्ति यदा प्रातिपदिकार्थः पारिभाषिकः पश्चात् अत्र कल्पनीयः पूर्वं प्रातिपदिकार्थमात्रे एतस्य किं तात्पर्यं तदानीं मात्रकार्थनम् अवधारणयति आचार्येण कोशप्रमाणत्वेन मनोरमायां लिखितं। तथा च अत्र मात्रशब्दः अन्ययोगविवक्षेदः तत्रापि स्पष्टप्रतिपत्तये वयं ब्रूमः अन्ये योगे व्यवच्छेदे इति कृत्वा एकः आचार्यः एवं कल्पयति। तथा च अत्र क्रमः समायाति अस्माकं कः स खलु क्रमः यतो हि अस्माकं प्रातिपदिकार्थ मात्रशब्दः मात्रशब्दस्य त्रिधः अस्माकम् एतद् अन्यः व्यवच्छेदः एवं च मध्ये योगः एवं प्रातिपदिकार्थस्य इतरस्मिन् अन्वयः अन्यस्मिन् अन्वयः पुनः अन्यत्वं भेदः अन्यः भेदवान् तथा च अन्य भेदस्य भेदाश्रये अन्वयः पुनः भेदाश्रयस्य योगे अन्वयः योगार्थस्य पुनः व्यवच्छेद पदार्थ अभावः तत्रान्वयः पुनः व्यवच्छेद पदार्थस्य पुनः प्रातिपदिके अन्वयः ततः प्रातिपदिकस्य प्रथमायाम् अन्वयः एवं च प्रथमायाः यथा अस्ततो अस्ति क्रियाया वर्तमान इति रीत्या स्याद् घटक तिवर्थ कर्तर्यन्वय पुनः तिङर्थ कर्तुः तत्र अन्वय अस्माकं वर्तते सत्तायाम् अन्वयः। तथा च प्रातिपदिकार्थमात्रे एतस्य अस्माकं प्रातिपदिकार्थपदार्थः प्रतियोगिता संबंधेन इतरस्मिन् अन्वेति भेदे भेदस्य स्वरूप संबंधेन भेदाश्रये अन्वेति पुनः भेदाश्रयस्य योगार्थे यस्य विषयता निरूपक बोधजनकत्व रूपः या योगार्थः तस्मिन् सा प्रतियोगिता संबंधेन अन्वेति पुनः सा च संबंधः स्वानिष्ठ प्रतियोगिता तत्व संबंधेन पुनः सा व्यवच्छेदे अन्वेति व्यवच्छेदस्य अस्माकं या अभाव पदार्थः सह अस्माकं स्वरूप संबंधेन प्रातिपदिके अन्वेति प्रातिपदिकं च स्वनिष्ठ उद्देश्यता निरूपित विधेयतावत्व संबंधेन प्रथमायाम् अन्वेति प्रथमा च अस्माकं अभेद संबंधेन तिवर्थ कर्तर्यन्वेति तिवर्थ कर्ता च अस्माकं व्रतत्व संबंधेन कर्तिता निरूपकत्व संबंधेन वा अस्माकं सत्तायाम् अन्वेति। तस्मात् प्रातिपदिकार्थमात्रे प्रथमा एतस्य संहत्य अर्थः जायते तत्र प्रतियोगिता संबंधावच्छिन्न प्रातिपदिकार्थत्वावच्छिन्न प्रातिपदिकार्थनिष्ठाया प्रकारता तैः प्रकारता निरूपिताया भेदत्वावच्छिन्ना भेदनिष्ठा विशेषता ताय विशेषता समानाधिकरण भेदत्वावच्छिन्नः एवं च स्वरूप संबंधावच्छिन्नाया प्रकारता तैः प्रकारता निरूपित आश्रयत्वावच्छिन्ना विशेषता ताय विशेषता समानाधिकरण प्रतियोगिता संबंधावच्छिन्न एवं च आश्रयत्वावच्छिन्नाया प्रकारता तद प्रकारता निरूपिता अस्माकं विषयता निरूपक बोधजनक तत्व संबंधावच्छिन्ने या विशेषता तादृश विशेषता समानाधिकरण स्वानिष्ठ प्रतियोगिता निरूपकत्व संबंधावच्छिन्न योगत्वावच्छिन्ना या प्रकारता तादृश प्रकारता निरूपिता अस्माकं वर्तते। तत्र भेदे विशेष भेदत्वावच्छिन्ना विशेषता तादृश अतः भेदोनाम् अभावः अभावत्वावच्छिन्ने वर्तते विशेषता तादृश स्वरूप संबंधावच्छिन्न व्यवच्छेदार्थ अभावत्वावच्छिन्न भावनिष्ठाया प्रकारता तादृश प्रकारता निरूपिता अस्माकं प्रातिपदिकत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण स्वानिष्ठ उद्देश्यता निरूपिता विधेयतावत्व संबंधावच्छिन्न प्रातिपदिकत्वावच्छिन्न प्रातिपदिकनिष्ठ प्रकारता निरूपिता प्रथमात्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न प्रथमात्वावच्छिन्न प्रथमानिष्ठया प्रकारता तस् प्रकारता निरूपिता तिवर्थ कर्तृत्वावच्छिन्न कर्तनिष्ठाया विशेषता
तद विशेषता समानाधिकरण कर्तृत्वावच्छिन्न प्रदत्त संबंधावच्छिन्न कथ निष्प्रकारता निरूपित सत्तात्वावच्छिन्ना विशेषता तद विशेषता का शाब्द बोधा प्रातिपदिकार्थ मात्रे प्रथमा स्यात् इत्यंशात् जायते। तथा सति अस्माकं किमा एवं लिंगग्रहण से एवमेव अर्थः कर्तव्यः परिमाणग्रहण से एवमेव अर्थः कर्तव्यः अन्यथा अन्ते हम सूत्रार्थ संपन्ने सति अस्य समग्रस्य व्याख्यानानन्तरं पाठनानन्तरं अहं स्वयमेव वक्ष्यामि। तथापि इदानीम् अस्माकं प्रातिपदिकार्थपदेन प्रातिपदिकात् निषक्तिविषयीभूतो अर्थः न गृह्यते अपितु कश्चन विलक्षणः परिभाषिकः अर्थः गृह्यते सचकः इत्याकांक्षायाम् अस्माकं नियतोपस्थितिका प्रातिपदिकार्थः श्रीमता आचार्येण भट्टोजी दीक्षितेन अर्थः लिखिता तस्य लेखनस्य अवतरणं करोति आचार्यः नागोजी भट्टः ननु कृष्णादि शब्दे लिंगस्यापि प्रातिपदिकार्थत्वात् लिंगग्रहणम् अनर्थकं स्यात् अतः नियतोपस्थितिकः प्रातिपदिकार्थः एवं रूपेण स कथयति। इदानीं नियता व्यापिका उपस्थिति यस्य अर्थस्य नियतोपस्थितिका इति व्याख्यानम् अस्माभिः सर्वैः क्रियते। एवञ्च अस्माकं सः साधुतयः साधुतमः कार्थः इति आकांक्षायां यतो हि नियतोपस्थितिकः प्रातिपदिकार्थः एतत्र नियतः का वर्तते अस्माकं व्यापिका नियतः नाम व्यापिका उपस्थिति यस्य अर्थस्य एवं आगच्छति तत् सर्वं मनसि निधाय यतो हि व्याप्यता यदि किंचित व्याप्यता अनुरूपित भवति इति सर्वं मनसि निधाय नियतोपस्थितिका इति शब्दस्य को अर्थः संभवति इति आकांक्षायां स्वयमेव आचार्यः लिखति यस्मिन् प्रातिपदिके उच्चरिते यस्य अर्थस्य नियमेन उपस्थिति भवति सः तदर्थः प्रातिपदिकार्थः। यस्मिन् प्रातिपदिके उच्चरिते सामान्यतः समन्वयः कर्तव्यः यस्मिन् यथा अस्माकं यदा शक्तिज्ञानम् अस्ति पदज्ञानं तु करण इति रीत्या शक्तिज्ञानम् अस्य प्रातिपदिकस्य कस्मिन् अर्थे शक्तिः इति सर्वं यदा अस्ति तदानीं यस्मिन् प्रातिपदिके यथा अस्माकं घट इति प्रातिपदिके उच्चरिते यस्य अर्थस्य घटत्वस्य घटस्य समवायस्य पुंस्तत्वस्य तयोः समवायस्य सोढ़ा प्रातिपदिकार्थपक्षे अस्माकं शब्दस्यापि घट शब्दस्यापि यस्मिन् प्रातिपदिके उच्चारिते घटिति प्रातिपदिके उच्चारिते यस्य अर्थस्य एतेषां पंचानाम् उतवा षण्णाम् अर्थानां किं भवति नियमेन अव्यभिचारेण उपस्थितिः बोधः जायते स एव अस्माकं नियतोपस्थितिकः इति भलति। अत्र वयं चिन्तयामः अत्र लिखितं वर्तते यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थिति भवति तदर्थः अस्याः पंक्तेः शाब्दबोधकः। अस्याः पंक्तेः किं तात्पर्यं वर्तते किम् इयं पंक्ति किं बोधयति तदानीम् आचार्याः एवं निरूपयन्ति परम्परायां यस्मिन् प्रातिपदिके उच्चारिते इत्यत्र या वर्तते अस्माकं यस्मिन् पदं तत्र अभेदेन प्रातिपदिके विशेषणं तथा च प्रातिपदिकं किमस्ति अस्माकं एतो हि तदपि अभेदेन अन्यत्र विशेषणम् उतवा उच्चारितमेव प्रातिपदिके विशेषणं भवतु न तथापि अत्र प्रातिपदिके या सप्तमी वर्तते तस्य निरूपितत्वं सप्तम्यर्थः प्रातिपदिक निरूपिता एवञ्च यस्य इत्यत्र यत्पदुत्तरया षष्ठी वर्तते तस्य विषयत्वं षष्ठ्यर्थः। तथा च नियमः वर्तते नियम कथयति यस्य अर्थस्य नियमेन इत्यत्र नियमेन तृतीया वर्तते तत्र नियमेन इत्यत्र यानि पूर्वकयम धातोः व्यापकत्वमर्थः यतो हि एवं अर्थः प्रतिभाति धूमो बह्नि व्याप्यः बह्नि तत्र वर्तते व्यापकभूतः बह्नि धूमं व्याप्नोति इति कृत्वा
व्याप्यता भूमे तिष्ठति व्यापकता बन्धौ तिष्ठति इति कृत्वा तत्र तत्र न्याय बोधन्यादिषु ग्रन्थेषु अपि नीपूर्वक यम धातो व्यापकत्व अर्थ एव अंगीकृतः तद्वत् अत्रापि नीपूर्वक यम धातोः किमस्ति अस्माकं व्यापकत्व अर्थः वर्तते। एवञ्च नियमेन इत्यत्रार्थः नियमपदार्थः व्यापकः तदुत्तरया वर्तते तृतीया तस्य तृतीयायाः अर्थः वर्तते अस्माकं सा वर्तते वैशिष्ट्यम्। एवञ्च केन सूत्रेण तत्र तृतीया वर्तते इत्थं भूतलक्षणे अनेन सूत्रेण या तृतीया तस्याः वर्तते अर्थः वैशिष्ट्यम् तथा च तच्च स्वरूप संबंधेन सप्तम्य अन्तर्यत पदार्थस्य अभेद संबंध क्रमः तस्य व्यापकत्वस्य स्वरूप संबंधेन अन्वयः करणीयः। एवञ्च अत्र अस्माकं सप्तम्यर्थ वर्तते अस्माकं या पदार्थः उच्चरित पदार्थः तस्मिन् उच्चरित पदार्थे यद पदस्य अभेद संबंधेन अन्वयः तस्माद्वति उच्चरित यद पदम तथा च पुनः उच्चरितस्य अभेद संबंधेन प्रातिपदिके किं कर्तव्यम् अन्वयः कर्तव्यः तथा च यन्निष्ठायाः प्रकारता तत्प्रकारता निरूपिताया विशेषता कुत्र वर्तते प्रातिपदिके तथा च उच्चारित तत्र वर्तते तन्निष्ठ प्रकारता निरूपिता विशेषतापि अस्माकं वर्तते प्रातिपदिके। पुनः तादृश प्रातिपदिकार्थस्य क्रमः इदानीं कुत्र अन्वयः कर्तव्यः एवञ्च यस्मिन् उच्चरिते यस्य अर्थस्य यः वर्तते उच्चरितः यत् प्रातिपदिकं तस्य यः पदार्थः तस्मिन् पदार्थे इदानीं यत् पदार्थस्य अभेदेन अन्वयः कृतः वर्तते। एवञ्च सप्तम्य पदार्थस्य निरूपितत्व संबंधेन व्यापकत्व घटकीभूतं यदा व्यापक घटकीभूतं यद् व्यापकत्वं तस्मिन् पदार्थे पुनः व्यापकत्वस्य च स्वरूप संबंधेन यतो व्यापकत्व उत्तरे वर्तते अस्माकं तृतीया तस्यार्थ वैशिष्ट्यं वैशिष्ट्यं च स्वरूप संबंधेन व्यापकत्वं स्वरूप संबंधेन उपस्थिति पदार्थे अन्वेति। एवञ्च किं लिखितं यस्य अर्थस्य नियमेन तस्मात् यद् पदार्थस्य वृत्तित्व संबंधेन कुत्र षष्ठ्यर्थ विषयतायाम् अन्वयः पुनः षष्ठ्यर्थ विषयतस्य निरूपितत्व स्वनिरूपितत्व संबंधेन उपस्थिति पदार्थे अन्वयः भवति इति अस्माकं कश्चन आचार्येण क्रमः कल्पितः भवति। किं भवति क्रमः कल्पितः वर्तते अस्य समग्रस्य संघत्य तत्र विशेष विशेषण भावेन महान् तत्र शाब्दबोधः भवति इति अस्माभिः यदा द्वितीयावसरः आगच्छति तदानीं संघत्य अहं ब्रवीमि। अत्र प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्यत्र प्रातिपदिकार्थपदेन पंचकम् इति प्रातिपदिकार्थः पक्षः अस्माभिः न स्वीक्रियते। एतस्मात् अन्यत्र यथा सम्पूर्ण नपुंसकात् इत्यादि स्थलेषु पंचकं प्रातिपदिकार्थः पक्षः अंगीकृतः वर्तते। अत्र किमस्ति अस्माकं कश्चन विलक्षणः पारिभाषिकः स च नियतोपस्थितिकः यस्मिन् उच्चरिते यस्य अर्थस्य नियमेन उपस्थितिः भवति सः सर्वोऽपि अस्माकं प्रातिपदिकार्थः तादृश प्रातिपदिकार्थ विशिष्टवाचकात् प्रातिपदिकात् प्रथमः भवति उत वा तादृश विशिष्टार्थवाच्ये प्रातिपदिकार्थे किं भवति अस्माकं प्रथमः भवति इति द्विधा अर्थः इत्युक्त्वा अत्र अहं विरमामि।